सख्याय च वर्ग्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगवे पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवदाय च दूरे वदाय च नमो मन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रकरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सक्व्याय च पन्याय च नमः शीघ्रत्याय च प्रवज्याय च नमः